Namaste, mama naam Shubhankarah. Today I am going to tell Bhagavad Gita chapter 15, shloka 1 to 20. Om Shri Paramatmane Namaha. Atha Panchadashodhyayah Purushottama Yogah. Shri Bhagavan Uvacha Urdhva Moolamadasyakam Ashvattam Prahuravyayam Chandamsi Yasya Parnani Yastam Veda Savedavite अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः पुनः प्रवृद्धा विषयप्रवाला अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्यविनिवृत्तकामा द्वन्द्वैः विमुक्ता सुखदुःखसंश्रैः गच्छन्ति मूढा पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतसनातनः मनःशास्त्राणीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामहीश्वरः गृहीत्वैतानि संयाति वायुर्गान्धानि वाशयात् स्तोत्रं चक्षुर्स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं शितं वापि मुञ्जानां वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाम्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसाः पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकाः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः प्रजाम्यन्नं चतुर्विधम् पश्य चाहं हृदि सन्निविष्टः मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके षडक्षाक्षरमेव च चरः सर्वाणि भूतानि कूटस्थमचलं ध्रुवम् उत्तमः पुरुषस्त्वज्ञः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यः ईश्वरः तस्मादक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदम् उक्तं मयाङ्गः एतद् बुद्धव बुद्धिमान् स्यात् कृताकृत्यश्च भारत ओम तत्सदिति श्रीमद्भगवद्गीतास्तु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम श्री पंचदशोऽध्यायः हरिः ओम. Thank you all for watching. Please like and subscribe.